अथैकोननवतितमः सर्गः। युध्यमानौ ततो दृष्ट्वा प्रसक्तौ नरराक्षसौ प्रभिन्नाविव मातङ्गौ परस्परजयैषिणौ तयोर्युद्धम् द्रष्टुकामो वरचापधरो बली शूरः स रावणभ्राता तस्थौ सङ्ग्राममूर्धनि ततो विस्फारयामास महद्धनुरवस्थितः उत्ससर्ज च तीक्ष्णाग्रान् राक्षसेषु महाशरान् ते शराशिखि संस्पर्शा निपतन्तः समाहिताः राक्षसान् द्रावयामासुर्वज्राणीव महागिरीन् विभीषणस्यानुचरास्तेऽपि शूलासि पट्टिशैः चिच्छिदुः समरे वीरान् राक्षसान् राक्षसोत्तमाः राक्षसैस्तैः परिवृतः सतदातु विभीषणः बभौ मध्ये प्रधृष्टानाम् कलभानामिव द्विपः ततः सञ्चोदमानो वै हरीन् रक्षोवधप्रियान् उवाच वचनम् काले कालज्ञो रक्षसाम्बरः एकोऽयम् राक्षसेन्द्रस्य पारायणमवस्थितः एतच्छेषम् बलम् तस्य किम् तिष्ठत हरीश्वराः अस्मिंश्च निहते पापे राक्षसे रणमूर्धनि रावणम् वर्जयित्वा तु शेषमस्य बलम् हतम् प्रहस्तो निहतो वीरो निकुम्भश्च महाबलः कुम्भकर्णश्च कुम्भश्च धूम्राक्षश्च निशाचरः जम्बुमाली महामाली तीक्ष्णवेगोशनिप्रभः सुप्तघ्नो यज्ञकोपश्च वज्रदंष्ट्रश्च राक्षसः संह्रादी विकटो ऋघ्नस्तपनो मन्द एव च प्रघासः प्रघसश्चैव प्रजङ्घो जङ्घ एव च अग्निकेतुश्च दुर्धर्षो रश्मिकेतुश्च वीर्यवान् विद्युज्जिह्वोद्विजिह्वश्च सूर्यशत्रुश्च राक्षसः अकम्पनः सुपार्श्वश्च चक्रमाली च राक्षसः कम्पनः सत्त्ववन्तौ तौ देवान्तकनरान्तकौ एतान्निहत्यातिबलान् बहून् राक्षससत्तमान् बाहुभ्याम् सागरम् तीर्त्वा लङ्घ्यताम् गोष्पदम् लघु एतावदेव शेषम्बो जेतव्यमिति वानराः हताः सर्वे समागम्य राक्षसा बलदर्पिताः अयुक्तम् निधनम् कर्तुम् पुत्रस्य जनितुर्मम घृणामपास्य रामार्थे निहन्याम् भ्रातुरात्मजम् हन्तु कामस्य मे बाष्पम् चक्षुश्चैव निरुध्यति तमेवैष महाबाहुर्लक्ष्मणः शमयिष्यति वानराघ्नत सम्भूय भृत्यानस्य समीपगान् इति तेनाति यशसा राक्षसेनाभिचोदिताः वानरेन्द्राजहुर्शिरे लाङ्गूलानि च विव्यधुः ततस्तु कपिशार्दूलाः क्ष्वेडन्तश्च पुनः पुनः मुमुचुर्विविधान्नादान् मेघान् दृष्ट्वेव बर्हिणः जाम्बवानपि तैः सर्वैः स्वयूथ्यैरभिसंवृतः तेष्मभिस्ताडयामासुर्नखैर्दन्तैश्च राक्षसान् निघ्नन्तमृक्षाधिपतिम् राक्षसास्ते महाबलाः परिवव्रुर्भयम् त्यक्त्वा तमनेकविधायुधाः शरैः परशुभिस्तीक्ष्णैः पट्टिशैर्यष्टितोमरैः जाम्बवन्तम् वृधे जघ्नुर्निघ्नन्तम् राक्षसीम् चमूम् ससम्प्रहारस्तु मुलः सञ्जज्ञे कपिरक्षसाम् देवासुराणाम् क्रुद्धानाम् यथा भीमो महास्वनः हनूमानपि सङ्क्रुद्धः सालमुत्पाट्य पर्वतात् स लक्ष्मणम् स्वयम् पृष्ठादवरोप्य महामनाः रक्षसाम् कदनम् चक्रे दुरासादः सहस्रशः स दत्त्वा तुमुलम् युद्धम् पितृव्यस्येन्द्रजिद्बली लक्ष्मणम् परवीरघ्नः पुनरेवाभ्यधावत तौ प्रयुद्धौ तदा वीरौ मृधे लक्ष्मणराक्षसौ शरौघानभिवर्षन्तौ जघ्नतुस्तौ परस्परम् अभीक्ष्णमन्तर्दधतुः शरजालैर्महाबलौ चन्द्रादित्याविवोष्णान्ते यथा मेघैस्तरस्विनौ न ह्यादानम् न सन्धानम् धनुषो वा परिग्रहः न विप्रमोक्षो बाणानाम् न विकर्षो न विग्रहः न मुष्टिप्रतिसन्धानम् न लक्ष्यप्रतिपादनम् अदृश्यततयोस्तत्र युध्यतोः पाणिलाघवात्
चापवेगप्रयुक्तैश्च बाणजालैः समन्ततः अन्तरिक्षेऽभिसम्पन्नेन रूपाणि चकाशिरे लक्ष्मणो रावणिम् प्राप्य रावणिश्चापि लक्ष्मणम् अव्यवस्था भवत्युग्रा ताभ्यामन्योन्यविग्रहे ताभ्यामुभाभ्याम् तरसा प्रसृष्टैर्विशिखैः शितैः निरन्तरमिवाकाशम् बभूव तमसावृतम् तैः पतद्भिश्च बहुभिस्तयोः शरशतैः शितैः दिशश्च प्रदिशश्चैव बभूवुः शरसङ्कुलाः तमसा विहितम् सर्वमासीत् प्रतिभयम् महत् अस्तङ्गते सहस्रांशौ संवृते तमसा च वै रुधिरौघा महानद्यः प्रावर्तन्त सहस्रशः क्रव्यादादारुणा वाग्भिश्चिक्षिपुर्भीमनिस्वनान् न तदानीम् बभौ वायुर्न च जज्वालपावकः स्वस्त्यस्तु लोकेभ्य इति जजल्पुस्ते महर्षयः सम्पेतुश्चात्र सन्तप्ता गन्धर्वाः सहचारणैः अथ राक्षससिंहस्य कृष्णान् कनकभूषणान् शरैश्चतुर्भ्यः सौमित्रिर्विव्याध चतुरोहयान् ततोपरेण भल्लेन पीतेन निशितेन च सम्पूर्णायतमुक्तेन सुपत्रेण सुवर्चसा महेन्द्राशनिकल्पेन सूतस्य विचरिष्यतः सतेन बाणाशनिना तलशब्दानुनादिना लाघवाद्राघवः श्रीमान् चिरः कायादपाहरत् स्वयम् तरिमहातेजा हते मन्दोदरीसुतः स्वयम् सारथ्यमकरोत् पुनश्च धनुरस्पृशत् तदद्भुतमभूत् तत्र सारथ्यम् पश्यतान्युधि हयेषु व्यग्रहस्तन्तम् विव्याधनिशितैः शरैः धनुष्यथ पुनर्व्यग्रम् हयेषु मुमुचे शरान् छिद्रेषु तेषु बाणौघैर्विचरन्तमभीतवत् अर्दयामास समरे सौमित्रिः शीघ्रकृत्तमः निहतम् सारथिम् दृष्ट्वा समरे रावणात्मजः प्रजहौ समरोद्धर्षम् विषण्णः स बभूवः विषण्णवदनम् दृष्ट्वा राक्षसम् हरियूथपाः ततः परमसंहृष्टा लक्ष्मणम् चाभ्यपूजयन् ततः प्रमाथीरभसः शरभो गन्धमादनः अमृष्यमाणाश्चत्वारश्चक्रुर्वेगम् हरीश्वराः ते चास्य हयमुख्येषु तूर्णमुत्पत्य वानराः चतुर्षु सुमहावीर्या निपेतुर्भीमविक्रमाः तेषामधिष्ठितानाम् तैर्वानरैः पर्वतोपमैः मुखेभ्यो रुधिरम् व्यक्तम् हयानाम् समवर्तत ते हयामथिता भग्ना व्यसवोधरणीम् गताः ते निहत्य हयांस्तस्य प्रमथ्य च महारथम् पुनरुत्पत्य वेगेन तस्थुर्लक्ष्मणपार्श्वतः सहताश्वादवप्लुत्य रथान्मथितसारथिः शरवर्षेण सौमित्रिमभ्यधावत रावणिः ततो महेन्द्रप्रतिमः स लक्ष्मणः पदातिनम् तम् निहतैर्हयोत्तमैः सृजन्तमाजौ निशितान् चरोत्तमान् भृशम् तदा बाणगणैर्व्यदारयत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 89तमः सर्गः।